व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य पञ्चमाध्यायस्य प्रथमपादस्य विचारः साम्प्रतं भवति। अद्य तेन तुल्यं क्रियाचेद्वतिः इति सूत्रस्य विषये वयं विचारं कुर्मः। तेन तुल्यं क्रियाचेद्वतिः इति सूत्रस्य विचारः काशिकाकारेण विधीयते। सः कथयति तेन इति तृतीया समर्थात् तुल्यम् इत्यस्मिन् अर्थे बतिः प्रत्ययः भवति। तृतीया समर्थात् इत्यस्य तात्पर्यं भवति तृतीयान्तात् प्रातिपदिकात्। तुल्यम् इत्यर्थे वतिः प्रत्ययः भवति, किन्तु यत् तुल्यं चेत् क्रिया चेत् सा भवति। यथा अत्र प्रयोगः दत्तः वर्तते, ब्राह्मणेन तुल्यं वर्तते। अत्र तृतीयान्तं पदं वर्तते ब्राह्मणेन, तृतीयान्तं प्रातिपदिकम्। तेन तुल्यम् अत्र तुल्यता केन क्रियते? क्रियया, वर्तनक्रियया। ब्राह्मणेन तुल्यं वर्तते, अत्र वर्तते इति क्रिया। तत्र येन तुल्यता भवति, ब्राह्मणेन तुल्यं वर्तते कश्चन अन्यः। यदेव दत्तः ब्राह्मणेन तुल्यं वर्तते या तुल्यः वर्तते। अत्र वर्तनक्रिया, अत्र सादृश्य नियामिका वर्तते। अर्थात यत् क्रियायुक्तः ब्राह्मणः तत् क्रियायुक्तः तद्वत् तत्सदृश क्रियायुक्तः वर्तते कश्चन देवदत्तादिः। एवं रीत्या अत्र तुल्यता वर्तते। अतः अत्र वति प्रत्ययः भवतेन ब्राह्मणवत् एवं राज्ञा तुल्यं वर्तते इति राजवत् एवं रूपेण एते प्रयोगाः साधिता भवन्ति। अत्र प्रश्नः भवति, अत्र सादृश्यं तुल्यता केन धर्मेण ग्रहीतुं शक्यते? यतोहि तुल्यता भवति यत् तत्र तुल्यता विषये अस्ति, तत्र जाति गुण क्रिया। जात्यापि तुल्यता भवति, गुणेनापि तुल्यता भवति, क्रिययापि तुल्यता भवति। अत्र क्रिया इति कथनेन गुणादेः त्यागः भवति इति कृत्वा क्रियाग्रहणं किं गुणतुल्यमाभूत्। पुत्रेण तुल्यः स्थूलः, अत्र स्थौल्यं गुणः वर्तते। तस्मात् हेतोः तत्र एतस्य सूत्रस्य प्रवृत्तिः वति ग्रहणात् वति विषये न भवति इति अत्र प्रतिपादितम्। तो एवं रीत्या अत्र विषये विचारः अत्र संजातः। यद्यपि एतस्मिन् विषये हरदत्तेन
भूयान् विचारः विहितः किन्तु स एव विचारः यतो हि कैयटग्रन्थे आगमिष्यति इति कृत्वा तस्य विषये किञ्चित् नोच्यते। भाष्यकारः अत्र कथयति एतस्य सूत्रविषये एव किञ्चित् कथनं वर्तते भगवतः भाष्यकारस्य। इदम् अयुक्तं वर्तते, इदम् अयुक्तं वर्तते इत्यनेन एतत् सूत्रं वा अयुक्तं वर्तते अथवा सूत्रोपात्तम् इदम् इति शब्दः या सूत्रोपात्तं वस्तु यस्य इदमा परामर्शः भवति तत् अयुक्तं वर्तते। किम् एतस्य प्रयोजनम् इदम् अयुक्तं वर्तते इत्यस्य। अतएव तस्मिन् विषये प्रश्नः भवति किम् अत्र अयुक्तं। सामान्यदृष्ट्या तु इदम् अयुक्तं इदं सूत्रम् अयुक्तं वर्तते अर्थात् युक्तिसङ्गतं नास्ति, एतत् सूत्रस्य आवश्यकता न वर्तते इत्येव रूपेण प्रतीयते। अतएव प्रश्नस्य तत्र एतस्य कथनस्य इदम् अयुक्तं वर्तते इति कथनस्य उपरि प्रश्नः भवति किम् अत्र अयुक्तम्, अयुक्तं किमस्ति। भाष्यकारः कथयति यत् तृतीया समर्थं क्रिया चेत् सा भवति इत्युच्यते। कथं च तृतीया समर्थानां क्रिया स्यात्। भवतः कथनं वर्तते यत् तृतीयान्तं यत् प्रातिपदिकं तेन तुल्यं यदा क्रिया भवति तदा तत्र वति प्रत्ययः क्रियते इति भवतः कथनं वर्तते। किन्तु अत्र प्रश्नः भवति कथं च तृतीया समर्थं नाम क्रिया स्यात्। क्रिया तृतीया समर्थं कथं भवितुमर्हति। यतो हि प्रातिपदिकं तृतीया समर्थं भवितुमर्हति किन्तु क्रिया कथं तृतीया समर्थं भवितुमर्हति। यतो सामर्थ्येन अपि तत्र तुल्यता ग्रहीतुं शक्या स्यात्। अत्र कैयटः अत्र विचार्यते तेन तुल्यम् इत्यनेन क्रमेण प्रकृति प्रत्यार्थौ निर्दिष्टौ। अत्र तृतीया समर्थ इति कथनेन प्रकृत्यर्थः निर्दिष्टः, क्रिया इति कथनेन प्रत्ययार्थो निर्दिष्टः। एवं तेन तुल्यं क्रिया चेत् गतिः इत्यनेन प्रकृति प्रत्ययार्थौ उभौ निर्दिष्टौ। तेन तुल्यम अर्थात तेन इति प्रातिपदिकस्य अर्थः तुल्यम इत्यनेन प्रत्ययार्थः। तत्र क्रियाग्रहणं प्रकृत्यर्थस्यैव विशेषणं भवति। कथं प्राधान्यात् व्यक्तिक्रम हेत्वभावात् विशेषणं न्याय्यम्। यदा व्यक्तिक्रम हेतुर्नास्ति तदा विशेषणं न्यायं भवति। एतच्च यद् विशेषणम् अत्र दत्तं वर्तते प्रकृत्यर्थस्य क्रिया इति, तो एतच्च असंभवात् अयुक्तम् इत्यर्थः। असंभवः वर्तते। ननु तेन इत्यस्य विभक्तिकेन क्रियाग्रहणे कथं सम्बन्धः। तेन इत्यस्य विभक्तिकत्वेन, विभक्तिकत्वं नाम विरुद्ध विभक्तिकत्वेन, विभक्तिकत्वेन नाम विरुद्ध विभक्तिकत्वेन अत्र समानाधिकरणं कथं भवितुमर्हति। यत् क्रिया इति प्रथमान्तं तेन इति तृतीयान्तम् अतः तत्र समान विभक्तिकत्वं भवति। तुल्यता विषये अत्र तु विरुद्ध विभक्तिकत्वं वर्तते। तेन इति तेन इत्यस्य निर्भक्तिकत्वेन क्रियाग्रहणेन कथं सम्बन्धः। अत्र उच्यते सोपस्कारत्वात् सूत्राणां यत् तत् तृतीया समर्थं क्रिया चेत् स भवति एवं संबंध संभवात् आदोषः। सूत्राणां सोपकारस्तत्वात् सूत्राणि यानि भवन्ति तानि कदा स्वीयम् अर्थं ददति।
तो अध्याहारादि सापेक्षत्वं तेषु वर्तते। यत् पदं तत्र नास्ति तस्य अध्याहारः क्रियते अनुवृत्तिर्वा क्रियते तस्य व्याख्यानं क्रियते इति कृत्वा तस्य सूत्रस्य तथार्थः सम्पद्यते। अतएव अत्र तत्र कैयटः कथयति सोपस्कारत्वात् सूत्राणां यत् तृतीया समर्थं क्रिया चेत् सा भवति इत्यर्थः। अत्र अध्याहारादि सापेक्षत्वात् सूत्राणां यत् तृतीया समर्थं क्रिया यदा तृतीया समर्थं क्रिया चेत् भवति तो सा तस्य क्रियाया तस्य तुल्यता वर्तते। तो एवं यदा वयं तस्य विषये संबंधं कुर्मः तदा संबंधस्य संभवात् अत्र दोषः न भवति एवं रूपेण विचारः जायते। अत्र कथञ्च तृतीया समर्थं नाम क्रिया सात् इति विषये कथञ्चेति प्रतीकमादाय अत्र भूयांसं विचारं प्रस्तौति कैयटः। अत्र तृतीया सत्त्ववाचिनः प्रातिपदिकात् विधीयते। यत् सत्त्ववाची प्रातिपदिकं वर्तते तस्मात् तृतीया विधानं भवति। क्रिया तु साध्यरूपत्वात् असत्त्वभूता। क्रिया साध्यरूपत्वात् असत्त्वभूता वर्तते। तत्र उक्तमपि वर्तते असत्त्वभूतो भावश्च तिङ्पदैरभिधीयते एव तत्र कथितं वर्तते। तो क्रिया तु साध्यरूपत्वात् असत्त्वभूता ततः विशेषण विशेष्य भावः तेन इत्यस्य क्रियया न संभवति इति कृत्वा असंभवातात् अयुक्तः इति कथनस्य तात्पर्यं वर्तते। यथा पाकादयः पचाद्यन्तवाच्याः सत्त्वधर्मसमन्वयात् क्रियाधर्मातीताः भवन्ति तथा च तत्र कृतोऽर्थप्रत्यया भावः। अतएव तत्र कृतोऽर्थप्रत्ययः तत्र न भवति। भोक्तुं पाकः इति नैव जायते। इत्यादौ धातुवाच्यक्रियापेक्षः तुमुनु प्रत्ययः। धातुवाच्यक्रियापेक्षा अत्र तुमुनु प्रत्ययः भवति। विभक्तिस्तु अत्र तृतीयादिः पाकादेः सत्त्वरूपाश्रय। यतोहि अत्र सत्त्वरूपः भावः कृदन्तपदैः अभिधीयते। विभक्तिस्तु तृतीयादिः पाकादेः सत्त्वरूपाश्रय न तु क्रियारूपताश्रय। पाकः इत्यत्र या विभक्तिः वर्तते अत्र पाकः पाको पाकः एव रूपेण सा तस्य सत्त्वरूपम् आश्रित्य वर्तते। क्रियारूपम् आश्रित्य नैव वर्तते। पचतीत्यादीनां तु क्रियावाचिनम् अप्रातिपदिकत्वात् असत्त्वभूतार्थाभिधानाच्च तृतीयाद्यभावः। तत्र पचत्यादीनां क्रियावाचिनां पचत्यादीयाः क्रियाः सन्ति तिङन्तक्रियाः तेषां प्रातिपदिकसंज्ञा न भवति। कथम् असत्त्वभूतार्थाभिधायित्वात्। अतः असत्त्वभूतार्थाभिधायित्वात् तत्र सत्त्ववाचकत्वं नास्ति। अतः तत्र तृतीयादिविभक्तिर्न भवति। कृत्वा हृत्वा कर्तुं हर्तुम् इत्यादीनाम् अव्ययकृताम् यद्यपि एतानि पदानि कृत्वा हृत्वा कर्तुं हर्तुं सुबन्तानि सन्ति येषाम् अव्ययसंज्ञा भवति। अक्त्वा तोसुन् कसुनः इति सूत्रेण कृण्मेजन्तः इत्यादि सूत्रेण एतेषाम् अव्ययसंज्ञा भवति। यद्यपि क्रियावाचित्वम् अस्ति तथा च पंचकृत्वः कृत्वा इति कृत्वोर्थोत्पत्तिर्भवति। तथापि असत्त्ववाचित्वात् तेभ्यः तृतीयाद्यभावः तृतीयादिविभक्तिर्न भवति। प्रातिपदिकार्थमात्रे तु प्रथमायाः एव उत्पत्ति जायते। तत्र शैतव्यः
एवं प्रभृताः याः क्रियाः सन्ति, यद्यपि क्रियावाच तत्र वाचकाः सन्ति, अतः तत्र तु तत्रापि विभक्तयः न स्युः असत्त्ववाचित्वात् इति प्रश्नः उदेति। तदा उच्यते शैतव्यादयः यद्यपि क्रियावचनाः पञ्चकृत्वा शैतव्यम् इति कृत्वोऽर्थ प्रदर्शनात् तथापि तत्र उपमानोपमेय अभाव असंभवः। तत्र उपमानोपमेय भावः तत्र कथमपि न संभवति। न भवति शैतव्येन तुल्यः देवदत्तः शैतव्येन तुल्यः शुक्लः इति प्रयोगः एवं रूपेण न भवति किल। यतोहि तुल्यता केवलं क्रियया न भवितुमर्हति। नहि भवति शब्दितेन तुल्यः देवदत्तः शैतव्येन तुल्यः शुक्लः एवं न भवति। कथमिति चेत् उपमानं प्रसिद्ध गुणक्रिया हेतुकं भवति। उपमानं यद् भवति प्रसिद्ध गुणक्रिया हेतुकं भवति। प्रसिद्धः गुणः भवेत्, क्रिया वा भवेत्। यदा अत्र अस्याश्चन्द्र इव मुखम्, तो अत्र एवं रूपेण अत्र चन्द्र इव मुखम् इत्यत्र यथा आह्लादकत्व गुणः चन्द्रमसि वर्तते तथैव मुखेपि वर्तते इति कृत्वा आह्लादकत्व रूपस्य गुणस्य तत्र सत्त्वात् तत्सादृश्यं चन्द्रस्य मुखे भवति इति कृत्वा चन्द्री मुखम् इति प्रयोगः भवति। किन्तु शैतव्येन तुल्यः शायकः एवं रूपेण कश्चन तत्र सादृश्यं नैव दृश्यते कुत्रापि। क्रियावतः क्रियोपमानं संभवति। क्रियावतः क्रियोपमानं संभवति। क्रिया तद्वतोः अत्यंत भेदात् यत् क्रिया तद्वतोः अत्यंत भेदः भवति। किन्तु क्रियाणामपि भिन्न जातीयानां नास्ति उपमानोपेय भावः। उभयोः क्रिययोः परस्पर सादृश्य भावः न भवति। उपमानोपेय भावः न भवति। शैतव्येन तुल्यम् आसितव्यम् इति प्रयोगः कथमपि न भवति। शैतव्येन तुल्यम् आसितव्यम् इति न भवति प्रयोगः। यतो तत्र भिन्नं स्वरूपं वर्तते। न कश्चित् तत्र सादृश्यावच्छेदक धर्मः एवं भूतः न भवितुमर्हति तत्र। अतः यत्र क्रियावान् वर्तते क्रिया वर्तते, क्रियावता क्रियया तत्र तुल्यता भवितुमर्हति, गुणेन तुल्यता भवितुमर्हति। किन्तु क्रिया उभययोः क्रिययोः न भवितुमर्हति। उभयोः क्रिययोः तत्र न भवितुमर्हति। एवं तत् शैतव्येन तुल्यम् आसितव्यम् इति एवं प्रयोगः न भवति। अत्यंत भेदः वर्तते। नास्ति एक जातीयानामपि शैतव्येन तुल्यं शैतव्यम् इति। एवं एक जातीयानामपि न भवति। शैतव्येन तुल्यं शैतव्यं यथा गौरिव गौः इति न भवति। गौ सदृशं गौरेव एवं गौरेव भवति। तत्सादृश्यं कथं तत्र स्यात्। तत्र भिन्नगुणत्वेन भवितुमर्हति। यदा शुक्ला गौरिव कृष्णा गौः इति भवितुमर्हति। तत्र केनचित् धर्मेण तत् सादृश्यं दातुं शक्यते। किन्तु शैतव्येन तुल्यं शैतव्यम् एवं तत्र प्रयोगः न भवति। नास्ति एक जातीयानामपि शैतव्येन तुल्यं शैतव्यं यथा गौरिव गौः इति प्रयोगः भवति। किं तात्पर्यं? येनैव हेतुनः एकः गौः तेनैव अपरः अपि गौः इति कः उपमानोपमेय भावः स्यात् तस्य। अर्थात उपमानोपमेय भाव विषयेपि केचन नियमाः भवन्ति। तै नियमैरेव तत्र उपमानोपमेय भावः गृह्यते। यत्र गौरिव गौ इति तथा न भवितुमर्हति इति कृत्वा अत्र यथा गौरिव गौ इति प्रयोगः न भवति एव शैतव्येन तुल्यं शैतव्यम् इति न भवति। उभयोः एकत्वात् कथमपि भेदस्य अभावात्। अत्रैव अग्रे कैयटः लिखति ननु आधार भेदात् एक जातीयानामपि भेदाश्रय उपमानोपमाय भावः भवति। यथा राज्ञः शैतव्येन तुल्यं देवदत्तस्य शैतव्यम्।
एवं तथा भवितुमर्हति। यदा शयनक्रिया तु एकैव वर्तते, किन्तु कर्तृभेदात् भेदः जायते। तो कर्तृभेदात् भेदस्य सत्त्वे अत्र राज्ञः शयितव्येन तुल्यं देवदत्तस्य शयितव्यम् इति भवितुमर्हति। यतो हि अत्र आधारभेदात् एक जातीयानामपि भेदाश्रयः उपमानविभागः भवितुमर्हति। यथा राजा शयनं करोति स्वकीये पर्यङ्के, तथैव देवदत्तः अपि तदैव रीत्या स्वकीय पर्यङ्के शयनं करोति इति धिया राज्ञः शयितव्येन तुल्यं देवदत्तस्य शयितव्यम् इति प्रयोगः भवितुमर्हति। उच्यते सापेक्षत्वात् अत्र प्रत्ययेन न भाव्यम्। अत्र सापेक्षत्वात् प्रत्ययः न स्यात्, अर्थात् वति प्रत्ययः अत्र न स्यात्। तुल्यता भवितुमर्हति, किन्तु अन्या रीत्या वति प्रत्ययं न कर्तुं शक्यते। अत्र राजवत् शयितव्यं देवदत्तस्य इति एवं रूपेण न भवितुमर्हति। पुनः प्रश्नः भवति, ननु यदा प्रकरणादिवशात् अपेक्षं निर्ज्ञातं भवति तदा प्रत्यय प्रसंगः। यदा प्रकरणादिवशात् अपेक्षं निर्ज्ञातं भवति, यद् अपेक्षं तु निर्ज्ञातं भवति, तदा तु तुल्यताम् आदाय प्रत्ययः स्यात्। तथा राजशयितव्येन तुल्यं देवदत्त शयितव्यम् इत्यत्र सापेक्षत्वाभावः, तथा स्थातव्येन तुल्यं गमनं मन्दत्वात्, नृत्येन तुल्यं गमनं बहुविकारत्वात्, एषु अस्त्रैः तथा भवितुमर्हति। भोक्तुं पाकः इत्यादौ च क्रियानिबन्धनकार्यदर्शनात् तैलपाकेन तुल्यः घृतपाकः इत्यादौ अपि तृतीया समर्थस्यापि क्रियावाचित्वम्। यदा एतेषु प्रयोगेषु तथा भवितुमर्हति चेत् कथं च तृतीया समर्थं नाम क्रिया स्यात् इति भवतः कथनं वर्तते इति विषये अत्र कैयटः वदति। अत्रोच्यते उपमानोपमेय भावः त्रितय सन्निधायतः। यत्र उपमानोपेय भावः भवति तत्र त्रितय सन्निधानस्य आवश्यकता वर्तते। कानि च तानि त्रितय सन्निधानानि सन्ति। उपमानम उपमेयः साधारण धर्मः इति स्वरूपत्रयं वर्तते। कैयटः कथयति तथैव। उपमानोपमेय भावस्त्रितय सन्निधानायत्तः येन उपमीयते यच्च उपमीयते यश्च तयोः साधारणो अर्थः नाम धर्मः। एतत्त्रयम् अवश्यम् अपेक्षं वर्तते। यदा एतत्त्रयस्य उपस्थितिर्नास्ति तत्र उपमेय उपमान भावः न भवितुमर्हति। तत्र यदा क्रिया उपमानत्वेन विवक्षते तदा असौ अवश्यापेक्ष साधारण धर्माधारत्वात् क्रियारूपतां हित्वा सत्वरूपतां प्रतिपद्यते। एवं तात्पर्यमस्ति। यदा क्रिया उपमानत्वेन विवक्षते तदा असौ अवश्यापेक्ष साधारण धर्माधारत्वात् क्रियारूपतां हित्वा नाम परित्यज्य सत्वरूपतां प्रतिपद्यते, सत्वरूपं धारयति इति मत्वा भाष्यकृता एतत् उक्तं वर्तते। कथं च तृतीया समर्थं नाम क्रिया स्यात् इति अतीव सूक्ष्मं विवेचनं
कैयटेन अत्र विहितं वर्तते। अत्र साधारण धर्माधारत्वात् इति विषये नागेशः किञ्चित् स्वकीयम् उद्भावनां प्रस्तौति। स्वकीयाम् उद्भावनाम् अत्र साधारण धर्माधारत्वात् यदा क्रिया उपमानत्वेन विक्षेते तदा असौ अवश्यापेक्ष साधारण धर्माधारत्वात् इति पंक्तिमादाय कैयट पंक्तिमादाय अत्र नागेशः कथयति साधारण धर्मान्वयित्वात् इत्यर्थः। साधारण धर्माधारत्वात् अर्थात् साधारण धर्मान्वयित्वात् इति तात्पर्यं वर्तते। अत्र स्वकीयं किमपि नूतनं विचारं प्रस्तौति नागेशः। सः कथयति परेतु अवश्यापेक्ष साधारण धर्माधारत्वात् इति व्याख्या न भाष्यानुगुणा तृतीया समर्थत्वस्य क्रियात्वाभावे हेतुतायाः भाष्यात् लाभात्। अर्थात् अत्र अवश्यापेक्ष साधारण धर्माधारत्वात् इति व्याख्यानं यद् वर्तते कथं च तृतीया समर्थं नाम क्रिया स्यात् इति विषये तद् उचितं नास्ति। न भाष्यानुगुणा अर्थात् भाष्यानुसारि तद् व्याख्यानं नास्ति। तृतीया समर्थत्वस्यैव क्रियात्वाभावे हेतुता इति भाष्यग्रन्थात् लभ्यते। किंच साधारण धर्मान्वयेपि यथा तत्र कारकान्वयः तथा वतिरपि स्यात्। तस्मात् अयमत्र भाष्यार्थः उपमानोपमेय भाव विषयं प्रकृतं तृतीया समर्थम उपमानम्। अत्र तृतीया समर्थम किमस्ति? उपमानोपमेय भाव विषयं प्रकृतं तृतीया समर्थम उपमानम्। तादृशी क्रिया न भवितुमर्हति। तथा हि न वै तिङन्तेन उपमानमस्ति इति गुत्तिचकितिव्यासर इति सूत्रभाष्ये भाष्यकारेण तत्र प्रकटितं व्याख्यातं वर्तते। तिङन्तग्रहणस्य क्रियोपलक्षणत्वात् असत्त्वभूतशैतव्याद्यर्थानाम् उपमानत्वमेव नास्ति। एवं च तेषां तुल्यादि योगाभावात् तेभ्यः तृतीया न भवितुमर्हति। तृतीयैव न पाकादि पदार्थस्य तृतीयान्वितस्य सत्वमेव। अर्थात् यत्र यत्र विभक्त्यान्वयः तत्र तत्र सत्वभूतार्थस्य उपलब्धिः वर्तते। यत्र सत्वभूतार्थः नास्ति तत्र प्रातिपदिक संज्ञा विभुत्पत्त्यादि कार्यं न भवति इति निश्चप्रजम् इति कथनस्य आशयः वर्तते नागेशस्य। तो न क्रियात्वं ब्राह्मणादि पदार्थस्य च एवं ब्राह्मणादि पदार्थस्य क्रियात्वम् अपि न भवति। एवं तात्पर्यम् अत्र प्रदीपोद्योताभ्यां कथं च तृतीया समर्थं नाम क्रिया स्यात् इत्यस्य उद्घाटितम्। अग्रे भाष्यकारः अत्र समाधानं वदति नैष दोषः। एवं अत्र दोषः नास्ति। कथमिति चेत् सर्व एते शब्दाः गुणसमुदायेषु वर्तन्ते। ब्राह्मणः, क्षत्रियः, वैश्यः, शूद्रः एते सर्वेपि गुणसमुदायः वर्तन्ते। आतश्च गुणसमुदाये वर्तते एवं ह्यः। यतः गुणसमुदाये एव एतेषां स्थितिर्वर्तते। अत्र भाष्यकारः प्रस्तौति कश्च ब्राह्मणः भवति तपःश्रुतं च योनिश्च एतद् ब्राह्मण कारणं तपःश्रुताभ्यां यो हीनः जाति ब्राह्मण एव सः। अर्थात ब्राह्मण कारकं किमस्ति? तपः श्रुतं योनिः। अतएव तत्र
गुणानां संकीर्तनं स्वाभाविकगुणानां संकीर्तनं गीतायामपि कृतं वर्तते। तत्र शमोदमस्तपः शौचं क्षान्तिरार्जवमेव च ज्ञानविज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजम्। एते गुणाः तपश्चर्या सदृशाः वर्तन्ते, ते ब्राह्मणेषु स्वाभाविकाः एते गुणाः भवन्ति। एवं श्रुतञ्च, श्रुतत्वं नाम वेद वेदांगोपांग अंगानाम् अध्ययनकर्तृत्वं, तेषां तत्र प्रौढाध्ययनं तदपि ब्राह्मणकारकं भवति। योनिश्च ब्राह्मणक्षत्रियाभ्यामेव न क्षम्यतां, तत्र ब्राह्मणी स्त्री ब्राह्मणपुरुषः उभाभ्यामुत्पन्नः सुतः ब्राह्मणः भवति। तद् ब्राह्मणी वर्तते, पुरुषः क्षत्रियः वर्तते चेत् तत्र प्रतिलोम जातिः स्यात्, वर्णसंकर जातिः। एवमेव ब्राह्मणः पुरुषः क्षत्रियादिः का तत्र स्त्री भवति चेत् तर्हि तत्र अनुलोम वर्णसंकरः, तत्र वर्णसंकर तत्र उत्पत्तिर्जायते। तस्मात् हेतोः यादृशः पुरुषः तादृशी एव अत्र स्त्री अपि स्यात्। ताभ्याम् उत्पन्नः पुत्रः एव तत्र स्वजातीयः भवति, भिन्नजातीयः वर्णसंकरो वा न भवति, एवं तात्पर्यं वर्तते। तर्हि एते गुणाः यत्र सन्ति तथा रूपाः तत्र ब्राह्मणः इति, क्षत्रियः इति, वैश्यः इति, शूद्रः इति एतद् अयं व्यवहारः भवति। तत्र यतोहि गुणसमुदायेषु एते ब्राह्मणः क्षत्रियः वैश्यः शूद्रः इति शब्दाः इति वर्तन्ते। तथा गौरः शुच्याचारः पिङ्गलः कपिलकेशः एतान् अभ्यन्तरान् ब्राह्मणे गुणान् कुर्वन्ति। तो कश्चन गौरः वर्तते, शुच्याचारः पवित्राचारः, पिङ्गलः, कपिलकेशः, एते बाह्यगुणाः वर्तन्ते। तो एतानपि अभ्यन्तरान् ब्राह्मणे गुणान् कुर्वन्ति अर्थान् वर्धयन्ति इत्यर्थः। समुदायेषु जो शब्दाः वृत्ताः अवेष्वपि वर्तन्ते, एवमपि नियमः वर्तते। यस्य शब्दस्य समुदाय प्रयोगः तस्य अवयवी प्रयोगः वर्तते। समुदायेषु वृत्ताः शब्दाः अवेषु वर्तन्ते। यथा पूर्वे पञ्चालाः उत्तरे पञ्चालाः, तैलं भुक्तं घृतं भुक्तं शुक्लः नीलः कृष्णः, एवं शब्दाः वर्तन्ते। तैलं भुक्तम् इत्युक्ते तैलत्वावच्छेदकावच्छेदेन सर्वस्य तैलस्य भोजनं न कश्चन कर्तुम् अर्हति। एवं घृतस्यापि तथा तत्र भोजनं न कर्तुं शक्नोति। किन्तु तैलस्य कश्चन अंशः, घृतस्य कश्चन अंशः तेन भुक्तः इति वक्तुं शक्यते। एवमेव पूर्वे पञ्चालः इति तत्र देशविशेषः प्रदेशविशेषो वा, तत्र पूर्वे पञ्चालाः, उत्तरे पञ्चालः इत्यत्रापि पञ्चालशब्दस्य अव्ययप्रयोगः भवति। एवम् अयं ब्राह्मणशब्दः समुदायवृत्तः वेष्वपि वर्तते। ब्राह्मणसमुदायः ब्राह्मणः, तत् घटकः कश्चन एकः जनोऽपि ब्राह्मणः भवति। तथा गुणयुक्तत्वात् एवं रूपेण अत्र विचारः कश्चन प्रकटितः वर्तते भगवता भाष्यकारेण। अत्रापि प्रदीपकारस्य चिन्तनम् अत्र शोभनं वर्तते। अतः तद्विषयेपि वयं चिन्तयामः। अत्र ब्राह्मणकारकम् इत्यत्र कथं समासः? यतो त्रिजकाभ्यां कर्तरि, अत्र कर्तरि षष्ठी वर्तते। तत्र त्रिजकनिमित्ता कर्मणि तस्याः अत्र समासनिषेधः स्यात्। अतः अत्र कर्तरिचिति सूत्रेण अत्र निषेधः स्यात्। चेदुच्यते शेषलक्षणस्य षष्ठी स्यात्, तो न ही सा त्रिजक संबंध निमित्ता भवितुमर्हेत्।
ब्राह्मण्य व्यपदेशस्य निमित्तमेतत् अतः अत्र कथम अत्र वर्तते किंतु भाष्यकारः क्षमताम् अत्र काशी प्रदीपकारः शेषष्ठी समासः इत्येव अत्र विचारं करोति अत्र शेषष्ठी समासः भवितुमर्हति अन्यथा अत्र समासः न स्यात् तपश्रुताभ्यां यो हीनः इत्यत्र ना तत्र तपश्रुताभ्यां हीनः नासौ परिपूर्णः ब्राह्मणः जातिलक्षणैकदेशाश्रयः तत्र ब्राह्मण शब्द प्रयोगः जाति अर्थात तस्मिन् तस्यां जातौ उत्पन्न इति कृत्वा तस्य ब्राह्मणी इति अभिधेयः भवति किन्तु तत्र सम्पूर्णः गुणः नास्ति इति कृत्वा स जात्या ब्राह्मणः न तु कर्मणा ब्राह्मण इति वक्तुं शक्यते शुच्याचारः इत्यस्य अनुपहताचारः शुच्या यत्र अनुपहताः आचाराः यत्र सन्ति अर्थात् सर्वान् आचारान् पालयति यः एतानपि अर्थात् गौरत्यादयः ब्राह्मण्यस्य पुराकल्पनेन अद्यत्वेपि क्वचित् तदन्वय दर्शनेन व्यञ्जकाः इति तानपि शब्दार्थान्तर्भूतत्वेन आश्रयन्ति यद्यप्यत्र गौरत्वं ब्राह्मण भिन्नेष्वपि वर्तते किन्तु शुच्याचारत्वं यथा ब्राह्मणेषु वर्तते तथा अन्यत्र न भवितुमर्हति अतएव गौरः शुच्याचारः पिङ्गलः कपिलकेशः इति विषयत्र उक्तं वर्तते अतः एते गुणाः अत्र व्यञ्जकाः इति वक्तुं शक्यते तद्बोधकाः न सन्ति व्यञ्जकाः सन्ति तानपि शब्दार्थभूतत्वेन आश्रयन्ति इत्यर्थः पूर्वे पञ्चाला इत्यस्य विषये कथयति कैयटः समुदाय रूप आरोपात् अवयवे समुदाय वृत्ति शब्द वृत्तिः इति पञ्चाल इति शब्दः समुदाय वर्तते किन्तु समुदाय रूपारोपात् अवयवे समुदाय वृत्ति शब्द वृत्तिः वर्तते समुदाय प्रयुक्तः यः शब्दः सः समुदाय वृत्ति तस्य समुदाय वृत्ति शब्दस्य अवयवे प्रयोगः इति सः शब्दः समुदाय वृत्ति शब्द वृत्तिः इति शब्दस्य प्रयोगः वर्तते एवमस्ति किल न तु उपात्तार्थ त्यागेन अर्थान्तराभिधानं शब्दानाम् उपपद्यते उपात्तार्थ स्वीकृतार्थ संप्राप्तार्थस्य त्यागेन अर्थान्तराभिधानं शब्दानां न उपपद्यते अर्थात् यस्य शब्दस्य यः मुख्यार्थः स तु प्रतीयते एव तस्य त्यागं कृत्वा अन्यार्थे तस्य वृत्तिं न कर्तुं शक्यते अतः अत्र लाक्षणिका तथा प्रयोगः भवितुमर्हति तत्र वृत्त्या अर्थात् तत्र साक्षात् अभिधया वृत्त्या तादृशः प्रयोगः न भवितुमर्हति इति तस्य तात्पर्यं वर्तते कथमिति चेत् एवम् उच्यते चेत् तर्हि शब्दार्थसम्बन्धस्य अनित्यत्वप्रसङ्गात् भाष्यकारः पस्वसान्निके स्वीकरोति शब्दोऽपि नित्यः अर्थोऽपि नित्यः तयोः वाच्यवाचकभाव यः सम्बन्धः सोऽपि नित्यः चेत् शब्दस्य पूर्वम् एकस्मिन् अर्थे वृत्तिः अनन्तरम् अपरे अर्थे वृत्तिः स्यात् अपरस्मिन् अर्थे वृत्तिः स्यात् तर्हि किं स्यात् शब्दार्थसम्बन्धस्य अनित्यता सिद्धा स्यात् अस्माद्हेतोः उपात्तार्थपरित्यागेनार्थान्तराभिधानं शब्दानां नैव उपपद्यते सिद्ध्यति शब्दार्थसम्बन्धस्य अनित्यत्वप्रसङ्गात् पूर्वादि शब्द सामानाधिकरण्याच्च अवयववृत्तित्वावसायः पूर्वादि शब्द सामानाधिकरण्यात् संसाधनः अवयववृत्तित्व अवसायः नाम निश्चयः यतत्र पूर्वे पाञ्चाले इति कृत्वा पूर्वशब्दः अवयववाची वर्तते अस्माद्धेतोः तत्सामानाधिकरण्ये प्रयुक्तः अत्र पाञ्चालशब्दोऽपि अवयवे प्रयुक्तः भवति अतः तत्र समुदायार्थस्य परित्यागः न भवति समुदायार्थस्य प्रतीतिः भवति तथैव तस्यापि अर्थस्य प्रतीतिः भवति
समुदाय वृत्तित्वे हि पांचालानाम् अत्र सामान्याधिकरणात् अवयववृत्तित्वस्य अवसायः निश्चयः भवति। समुदाय वृत्तित्वे हि पांचालानां पूर्वः पांचालानां पूर्व इति षष्ठ्या भाव्यम्, अर्थात् पूर्वे पंचाला इति न स्यात्, पंचालानां पूर्वः एवं प्रयोगः स्यात्, किन्तु प्रयोगः भवति पूर्वे पांचाला उत्तरे पांचाला इति प्रयोगः भवति। अतः अत्र सामानाधिकरणं वर्तते। एवं तैलं भुक्तम् इत्यत्रापि तथा यदा द्रव्य संस्कृते विशिष्ट मात्रा युक्तेर्थे तैलादयः वर्तन्ते तदा येषां समुदाय शब्दत्वम्। यदा द्रव्य संस्कृते विशिष्ट मात्रा युक्तेर्थे तैलादि शब्दानां प्रयोगः भवति तदा येषां समुदाय शब्दतः समुदायार्थ बोधकत्वम्। एकदेशोपयोगे च यदा तैलं भुक्तं प्रयोगः तदा अवयववृत्तित्वम् अवसेयम्, तदा समुदाय वृत्तित्वं तस्य न भवति। यदा तु जातिशब्दाः तैलादयः तदा संस्थानप्रमाणनिरपेक्षाः जातिसमाश्रयेण वर्तन्ते, किन्तु तत् उदाहरणम् एतस्य न भवितुमर्हति। अत एव उक्तम् अत्र जातिसमाश्रयेण वर्तन्ते इति अनुदाहरणम् एतत् उदाहरणं न भवितुमर्हति। क्योंकि अस्माकं क्या सिद्धान्तः अवेषु समुदायेषु प्रयुक्ताः शब्दावेषु प्रयुज्यन्ते इति कथनस्य विषये अत्र एवं प्रयोगः वर्तते इति कृत्वा एतत् कथनं भवति भाष्यकारस्य तस्यैव विषये अत्र कैयटः प्रतिपादयति। यदा तु जातिशब्दाः तैलादयः तदा संस्थानप्रमाणनिरपेक्षाः जातिसमाश्रयेण वर्तन्ते इति अनुदाहरणम् एतत् उदाहरणं न भवितुमर्हति। एवं शुक्लः नीलः कृष्णः इति विषये विचिन्तनमस्ति। स्वयं अशुक्लोऽपि अवयवः शुक्लसमुदाय सम्बन्धात् तद्रूपारोपात् शुक्लः इत्युच्यते। स्वयं अशुक्लः वर्तते, अशुक्लोऽपि अवयवः, किन्तु शुक्लसमुदाय सम्बद्धः भवति। तदा तस्य सम्बन्धस्य तद्रूपस्य आरोपः तत्र जायते। यथा काश्चन स्त्रियः गच्छन्ति तत्र बह्व्यः शुक्लां शाटिकां धारितवत्यः वर्तन्ते। काचन एका तत्र भिन्नरूपां शाटिकां धारितवती वर्तते, किन्तु समुदाय प्रयोगः तत्र शुक्लशाटिकाः गच्छन्ति इति प्रयोगः जायते। तो एवमेव अत्र तस्य भिन्नं रूपं रूपे भिन्ने रूपेऽपि शुक्लत्वारोपः, अतएव तादृशः प्रयोगः जायते। स्वयं शुक्लोऽपि अवयवः शुक्लसमुदाय सम्बन्धात् तद्रूपारोपात् शुक्ल इत्युच्यते। एवं अयं ब्राह्मण शब्दः समुदाय वृत्तः आरोपात् अवयवेष्वपि वर्तते इति तात्पर्यं वर्तते। अतएव अत्र लिखति कैयटः यैव क्रियोपमेये श्रूयते तस्यामे ब्राह्मणादि शब्दः वर्तते इत्यर्थः। ब्राह्मणेन तुल्यम् अधीते ब्राह्मण वदिते क्षत्रियः त्वध्ययन क्रिया विशेषणत्वात् तुल्यम् इति द्वितीयापि वर्तते नपुंसकत्वमपि वर्तते। ब्राह्मणाध्ययनेन च क्षत्रियाध्ययनस्य तुल्यत्व संभवात् सामर्थ्यात् ब्राह्मण शब्दस्य वृत्तिः तत्र वर्तते। उपपद्यते तृतीया समर्थस्य क्रियावाचित्वमपि। अग्रे तत्र कथयति अत्र प्रदीपकारः ननु भिन्नकर्तृकयोः अध्ययनयोः तुल्यत्वे आश्रीयमाणे अन्यः साधारणधर्मः अपेक्षणीयः। अत्र भिन्नकर्तृकयोः अध्ययनयोः तुल्यत्वे आश्रीयमाणे अन्यः साधारणधर्मः अत्र अपेक्षणीयः भवति। कर्त्रोरेव तु उपमानोपमेयत्वे अध्ययनमेव साधारणधर्मः यदुच्यते नास्ति। कथं
तत्र कर्तुरेव तु उपमानोपमेयत्वे अध्ययनमेव साधारण इति नास्ति धर्मान्तरापेक्षा इति कश्चन कथयति चेत् तदा उच्यते शब्दानुपात्ता अपि यथा चन्द्रैः मुखम् अस्याः इत्यादौ कान्त्यादयः प्रतीयन्ते तथा अत्रापि सौष्ठवादयः प्रत्येष्यन्ते। यथा अत्र चन्द्रैः मुखम् अस्याः इत्यत्र कान्त्यादयः चन्द्रकान्तिरिव कान्त्वादयः धर्माः तत्र स्वतः प्रतीयन्ते भिन्नतयापि तथैव अत्रापि ब्राह्मणवधिते क्षत्रियः अत्र ब्राह्मणस्य तुल्यता क्षत्रिये भवति अध्ययनरूप साधारण धर्मेण तथापि अत्र तथा सौष्ठवादि यथा ब्राह्मणस्य अध्ययनम् अतीव सौष्ठवं वर्तते तथैव एतस्य क्षत्रियस्यापि तद्वदेव तत्तुल्यमेव तथा अध्ययन सौष्ठवं वर्तते सौष्ठवादिगुणाः तत्र प्रतीयन्ते एवं तथा अत्रापि सौष्ठवादयः प्रत्येष्यन्ते अर्थात् तेषां तथा अपेक्षा भवत्येव। ननु चोक्तं साधारण धर्माधारत्वात् सत्वरूपापत्या क्रियारूपहानिः इत्यपि एका जिज्ञासा भवति। एवं तर्हि सामर्थ्यात् भूर्पूर्वगत्याश्रयणं यस्य अर्थस्य क्रियारूपता अभूत सा सम्प्रति क्रियारूपातीतोऽपि सत्वभावापन्नः तृतीयान्त शब्दवाच्य परिगृहीष्यते। अतएव ब्राह्मणादयः शैतव्यादयश्च भूतपूर्व क्रियारूपवाच्यत्वेन तुल्या इति सम्प्रति क्रियारूपार्थवाच्य संभवात् भूर्पूर्वगतिरभिपूयते इत्यपि समाधानम् अत्र कैयटेन दत्तम्। अत्र कश्चन विचारः नागेशस्यापि वर्तते किन्तु समयाभावात् अत्रैव विरम्यते। आगामिनि दिने एतस्मिन् विषये अवशिष्टं यत् व्याख्यानं वर्तते तद्विषये वयं वदिष्यामः। अद्य अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।